कवचन एण्टन यैस्तु भक्त्या स्मृता नूनन् तेषाम् वृद्धिः प्रजायते ये त्वाम् स्मरन्ति देवेशि रक्षसेतान्न संशयः प्रेतसंस्थातु चामुण्डा वाराहीमहिषासन ऐन्द्री गजसमारूढ वैष्णवी गरुडासना माहेश्वरी कौमारी कौमारीशिखिवाहना लक्ष्मीः पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहन ब्राह्मे हंससमारूढा सर्वाभरणभूषित इत्येता मातर सर्वा सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खम् चक्रम् गदाम् शक्तिम् हलम् च मुसलायुधम् खेटकम् तोमरम् चैव परचम्पाशमेव च